अथ 54 सर्गः। ते तु तस्मिन्महावृक्षे उषित्वा रजनीम् शुभाम् विमलेऽभ्युदिते सूर्ये तस्माद्देशात् प्रतस्थिरे यत्र भागीरथीम् गङ्गाम् यमुनाभिप्रवर्तते जग्मुस्तम् देशमुद्दिश्य विगाह्य सुमहद्वनम् ते भूमिभागान् विविधान् देशांश्चापि मनोहरान् अदृष्टपूर्वान् पश्यन्तस्तत्र तत्र यशस्विनः यथा क्षेमेण सम्पश्यन् पुष्पितान् विविधान् द्रुमान् निर्वृत्तमात्रे दिवसे रामः सौमित्रिमब्रवीत् प्रयागमभितः पश्य सौमित्रे धूममुत्तमम् अग्नेर्भगवतः केतुम् मन्ये सन्निहितो मुनिः नूनम् प्राप्ता स्म सम्भेदम् गङ्गा यमुनयोर्वयम् तथा हि श्रूयते शब्दो वारिणोर्वारिघर्षजः दारूणि परिभिन्नानि वनजैरुपजीविभिः छिन्नाश्चाप्याश्रमे चैते दृश्यन्ते विविधा द्रुमाः धन्विनौ तौ सुखम् गत्वा लम्बमाने दिवाकरे गङ्गायमुनयोः सन्धौ प्रापतुर्निलयम् मुनेः रामस्त्वाश्रममासाद्य त्रासयन् मृगपक्षिणः गत्वा मुहूर्तमध्वानम् भरद्वाजमुपागमत् ततस्त्वाश्रममासाद्य मुनेर्दर्शनकाङ्क्षिणौ सीतयानुगतौ वीरौ दूरादेवावतस्थतुः स प्रविश्य महात्मानमृषिम् शिष्यगणैर्वृतम् संशितव्रतमेकाग्रम् तपसा लब्धचक्षुषम् हुताग्निहोत्रम् दृष्ट्वैव महाभागः कृताञ्जलिः रामः सौमित्रिणा सार्धम् सीतया चाभ्यवादयत् न्यवेदयत चात्मानम् तस्मै लक्ष्मणपूर्वजः पुत्रौ दशरथस्यावाम् भगवन् रामलक्ष्मणौ भार्या ममेयम् कल्याणी वैदेही जनकात्मजा माम् चानुयाता विजनम् तपोवनमनिन्दिता पित्रा प्रव्राज्यमानम् माम् सौमित्रिरनुजः प्रियः अयमन्वगमद्भ्राता वनमेव धृतव्रतः पित्रा नियुक्ता भगवन् प्रवेक्ष्यामस्तपोवनम् धर्ममेवाचरिष्यामस्तत्र मूलफलाशनाः तस्य तद्वचनम् श्रुत्वा राजपुत्रस्य धीमतः उपानयत धर्मात्मा गामर्घ्यमुदकम् ततः नानाविधानम् नरसान् वन्यमूलफलाश्रयान् तेभ्यो ददौ तप्ततपावासम् चैवाभ्यकल्पयत् मृगपक्षिभिरासीनो मुनिभिश्च समन्ततः राममागतमभ्यर्च्य स्वागतेनागतम् मुनिः प्रतिगृह्यतु तामर्चामुपविष्टम् स राघवम् भरद्वाजो ब्रवीद्वाक्यम् धर्मयुक्तमिदम् तदा चिरस्य खलु काकुत्स्थ पश्याम्यहमुपागतम् श्रुतम् तव मया चैव विवासनमकारणम् अवकाशो विविक्तोऽयम् महानद्योः समागमे पुण्यश्च रमणीयश्च वसत्विह भवान् सुखम् एवमुक्तस्तु वचनम् भरद्वाजेन राघवः प्रत्युवाच शुभम् वाक्यम् रामः सर्वहिते रतः भगवन्नित आसन्नः पौरजानपदो जनः सुदर्शमिह माम् प्रेक्ष्य मन्येऽहमिममाश्रमम् आगमिष्यति वैदेहीम् माम् चाभिप्रेक्षको जनः अनेन कारणेनाहमिह वासम् न रोचये एकान्ते पश्य भगवन्नाश्रमस्थानमुत्तमम् रमते यत्र वैदेही सुखार्हा जनकात्मजा एतच्छ्रुत्वा शुभम् वाक्यम् भरद्वाजो महामुनिः राघवस्य तु तद्वाक्यमर्थग्राहकमब्रवीत् दशक्रोश इतस्तात गिरिर्यस्मिन्निवत्स्यसि महर्षिसेवितः पुण्यः पर्वतः शुभदर्शनः गोलाङ्गूलानुचरितो वानरर्क्षनिषेवितः चित्रकूट इति ख्यातो गन्धमादनसन्निभः यावता चित्रकूटस्य नरः शृङ्गाण्यवेक्षते कल्याणानि समाधत्ते न पापे कुरुते मनः ऋषयस्तत्र बहवो विहृत्य शरदाम् शतम् तपसा दिवमारूढाः कपालशिरसा सह
प्रविविक्तमहम् मन्ये तम् वा सम्भवतः सुखम् इह वा वनवासाय वसराम मया सह स रामम् सर्वकामैस्तम् भरद्वाजः प्रियातिथिम् स भार्यम् सह च भ्रात्रा प्रतिजग्राह हर्षयन् तस्य प्रयागे रामस्य तम् महर्षिमुपेयुषः प्रपन्ना रजनी पुण्या चित्राः कथयतः कथाः सीता तृतीयः काकुत्स्थः परिश्रान्तः सुखोचितः भरद्वाजाश्रमे रम्ये ताम् रात्रिमवसत्सुखम् प्रभातायाम् तु शर्वर्याम् भरद्वाजमुपागमत् उवाच नरशार्दूलो मुनिम् ज्वलिततेजसम् शर्वरीम् भगवन्नद्य सत्यशीलतवाश्रमे उषितास्मोह वसति मनुजानातु नो भवान् रात्र्याम् तु तस्याम् युष्टायाम् भरद्वाजो ब्रवीदिदम् मधुमूलफलोपेतम् चित्रकूटम् व्रजेतिह वासमौपैकम् मन्ये तव राम महाबला नानानगगणोपेतः किन्नरो रगसेवितः मयूरनादाभिरतो गजराजनिषेवितः गम्यताम् भवता शैलश्चित्रकूटः सविश्रुतः पुण्यश्च रमणीयश्च बहुमूलफलायुतः तत्र कुञ्जरयूथानि मृगयूथानि चैव हि विचरन्ति वनान्तेषु तानि द्रक्ष्यसि राघव सरित्प्रस्रवणप्रस्थान्दरीकन्दरनिर्झरान् चरतः सीतया सार्धम् नन्दिष्यति मनस्तव प्रहृष्टको यष्टिभको किल स्वनैर्विनोदयम् तम् च सुखम् परम् शिवम् मृगैश्च मत्तैर्बहुभिश्च कुञ्जरैः सुरम्यमासाद्य समावसाश्रयम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 54 सर्गः।